श्री शनि राहु केतु अष्टोत्तर शतनामावलिः। ॐ शनैश्चराय नमः। ॐ राहवे नमः। ॐ केतवे नमः। ॐ शान्ताय नमः। ॐ संहिकेयाय नमः। ॐ स्थूलशिरसे नमः। ॐ सार्वभौमाय नमः। ॐ विधुन्तुदाय नमः। ॐ शिरोमात्राय नमः। ॐ मन्दगतये नमः। ॐ सुराशत्रवे नमः। ॐ ध्वजाकृतये नमः। ॐ कृष्णाय नमः। ॐ तमसे नमः। ॐ नवग्रहयुताय नमः। ॐ सूर्यापुत्राय नमः। ॐ गुहाय नमः। ॐ सिंहिकासुताय नमः। ॐ दीर्घदेहाय नमः। ॐ कालद्रूपाय नमः। ॐ महाभीताय नमः। ॐ मन्दप्रभाय नमः। ॐ दीर्घकेशाय नमः। ॐ चित्रवर्णाय नमः। ॐ भीमाय नमः। ॐ महालोचनाय नमः। ॐ पिङ्गलाक्षाय नमः। ॐ उग्रनेत्राय नमः। ॐ क्रूरात्मने नमः। ॐ सुप्रसन्नाय नमः। ॐ घोराय नमः। ॐ भुजगेन्द्राय नमः। ॐ क्रूरलोचनाय नमः। ॐ छायासुताय नमः। ॐ नीलजीमूताय नमः। ॐ गदाधराय नमः। ॐ शिखिने नमः। ॐ चतुर्भुजाय नमः। ॐ तीक्ष्णदंष्ट्राय नमः। ॐ विकटाय नमः। ॐ खड्गधारिणे नमः। ॐ बीजरूपाय नमः। ॐ वरेण्याय नमः। ॐ शूलायुधाय नमः। ॐ महाबलाय नमः। ॐ पिङ्गलाय नमः। ॐ मेषवाहनाय नमः। ॐ घोररूपाय नमः। ॐ नीलवस्त्राय नमः। ॐ शूर्पाकाराय नमः। ॐ सुदीर्घाय नमः। ॐ अञ्जनाभाय नमः। ॐ कृष्णवस्त्राय नमः। ॐ धूम्रवर्णाय नमः। ॐ रौद्राय नमः। ॐ रक्तनेत्राय नमः। ॐ कपिलाक्षाय नमः। ॐ सूर्यशत्रवे नमः। ॐ तीक्ष्णदंष्ट्रिणे नमः। ॐ शिवप्रियाय नमः। ॐ महाकायाय नमः। ॐ भीषणाय नमः। ॐ महाभीमाय नमः। ॐ पूज्याय नमः। ॐ ग्रहाधिपाय नमः। ॐ कालार्पाय नमः। ॐ कालज्ञाय नमः। ॐ छायापुत्राय नमः। ॐ ग्रहाग्रण्याय नमः। ॐ क्रूरचेष्टाय नमः। ॐ सर्पराजाय नमः। ॐ भयङ्कर अनुग्रहाय नमः। ॐ सुस्थिराय नमः। ॐ महावीराय नमः। ॐ रक्तमाल्यधराय नमः। ॐ यमाग्रजाय नमः। ॐ तमोरूपाय नमः। ॐ महाशिरसे नमः। ॐ नीललोहिताय नमः। ॐ विरूपाक्षाय नमः। ॐ वैश्वानराय नमः। ॐ वरेण्याय नमः। ॐ अजिताय नमः। ॐ धूम्रलोचनाय नमः। ॐ असुरेन्द्राय नमः। ॐ गुह्याय नमः। ॐ छन्दोवाहनाय नमः। ॐ नीलपीताय नमः। ॐ वन्द्याय नमः। ॐ भानुशत्रवे नमः। ॐ सर्वपीडाहराय नमः। ॐ वरेण्याय नमः। ॐ क्रूरकर्मणे नमः। ॐ रौद्रनेत्राय नमः। ॐ वपुष्मते नमः। ॐ सिंहिकागर्भाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सुलोचनाय नमः। ॐ महाकालीप्रियाय नमः। ॐ ग्रहराजाय नमः। ॐ गुणात्मने नमः। ॐ केतुने नमः। ॐ कम्बलाय नमः। ॐ सर्ववन्द्याय नमः। ॐ स्वरभानवे नमः। ॐ गम्भीराय नमः। ॐ तुष्टाय नमः। ॐ पाशपाणये नमः। ॐ शनैश्चराय नमः। ॐ राहवे नमः। ॐ केतवे नमः। ॐ शान्ताय नमः। ॐ संहिकेयाय नमः। ॐ स्थूलशिरसे नमः। ॐ सार्वभौमाय नमः। ॐ विधुन्तुदाय नमः। ॐ शिरोमात्राय नमः। ॐ मन्दगतये नमः। ॐ सुराशत्रवे नमः। ॐ ध्वजाकृतये नमः। ॐ कृष्णाय नमः। ॐ तमसे नमः। ॐ नवग्रहयुताय नमः। ॐ सूर्यापुत्राय नमः। ॐ गुहाय नमः। ॐ सिंहिकासुताय नमः। ॐ दीर्घदेहाय नमः। ॐ कालद्रूपाय नमः। ॐ महाभीताय नमः। ॐ मन्दप्रभाय नमः। ॐ दीर्घकेशाय नमः। ॐ चित्रवर्णाय नमः। ॐ भीमाय नमः। ॐ महालोचनाय नमः। ॐ पिङ्गलाक्षाय नमः। ॐ उग्रनेत्राय नमः। ॐ क्रूरात्मने नमः। ॐ सुप्रसन्नाय नमः। ॐ घोराय नमः। ॐ भुजगेन्द्राय नमः। ॐ क्रूरलोचनाय नमः। ॐ छायासुताय नमः। ॐ नीलजीमूताय नमः। ॐ गदाधराय नमः। ॐ शिखिने नमः। ॐ चतुर्भुजाय नमः। ॐ तीक्ष्णदंष्ट्राय नमः। ॐ विकटाय नमः। ॐ खड्गधारिणे नमः। ॐ बीजरूपाय नमः। ॐ वरेण्याय नमः। ॐ शूलायुधाय नमः। ॐ महाबलाय नमः। ॐ पिङ्गलाय नमः। ॐ मेषवाहनाय नमः। ॐ घोररूपाय नमः। ॐ नीलवस्त्राय नमः। ॐ शूर्पाकाराय नमः। ॐ सुदीर्घाय नमः। ॐ अञ्जनाभाय नमः। ॐ कृष्णवस्त्राय नमः। ॐ धूम्रवर्णाय नमः। ॐ रौद्राय नमः। ॐ रक्तनेत्राय नमः। ॐ कपिलाक्षाय नमः। ॐ सूर्यशत्रवे नमः। ॐ तीक्ष्णदंष्ट्रिणे नमः। ॐ शिवप्रियाय नमः। ॐ महाकायाय नमः। ॐ भीषणाय नमः। ॐ महाभीमाय नमः। ॐ पूज्याय नमः। ॐ ग्रहाधिपाय नमः। ॐ कालार्पाय नमः। ॐ कालज्ञाय नमः। ॐ छायापुत्राय नमः। ॐ ग्रहाग्रण्याय नमः। ॐ क्रूरचेष्टाय नमः। ॐ सर्पराजाय नमः। ॐ भयङ्कर अनुग्रहाय नमः। ॐ सुस्थिराय नमः। ॐ महावीराय नमः। ॐ रक्तमाल्यधराय नमः। ॐ यमाग्रजाय नमः। ॐ तमोरूपाय नमः। ॐ महाशिरसे नमः। ॐ नीललोहिताय नमः। ॐ विरूपाक्षाय नमः। ॐ वैश्वानराय नमः। ॐ वरेण्याय नमः। ॐ अजिताय नमः। ॐ धूम्रलोचनाय नमः। ॐ असुरेन्द्राय नमः। ॐ गुह्याय नमः। ॐ छन्दोवाहनाय नमः। ॐ नीलपीताय नमः। ॐ वन्द्याय नमः। ॐ भानुशत्रवे नमः। ॐ सर्वपीडाहराय नमः। ॐ वरेण्याय नमः। ॐ क्रूरकर्मणे नमः। ॐ रौद्रनेत्राय नमः। ॐ वपुष्मते नमः। ॐ सिंहिकागर्भाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सुलोचनाय नमः। ॐ महाकालीप्रियाय नमः। ॐ ग्रहराजाय नमः। ॐ गुणात्मने नमः। ॐ केतुने नमः। ॐ कम्बलाय नमः। ॐ सर्ववन्द्याय नमः। ॐ स्वरभानवे नमः। ॐ गम्भीराय नमः। ॐ तुष्टाय नमः। ॐ पाशपाणये नमः। ॐ शनैश्चराय नमः। ॐ राहवे नमः। ॐ केतवे नमः। ॐ शान्ताय नमः। ॐ संहिकेयाय नमः। ॐ स्थूलशिरसे नमः। ॐ सार्वभौमाय नमः। ॐ विधुन्तुदाय नमः। ॐ शिरोमात्राय नमः। ॐ मन्दगतये नमः। ॐ सुराशत्रवे नमः। ॐ ध्वजाकृतये नमः। ॐ कृष्णाय नमः। ॐ तमसे नमः। ॐ नवग्रहयुताय नमः। ॐ सूर्यापुत्राय नमः। ॐ गुहाय नमः। ॐ सिंहिकासुताय नमः। ॐ दीर्घदेहाय नमः। ॐ कालद्रूपाय नमः। ॐ महाभीताय नमः। ॐ मन्दप्रभाय नमः। ॐ दीर्घकेशाय नमः। ॐ चित्रवर्णाय नमः। ॐ भीमाय नमः। ॐ महालोचनाय नमः। ॐ पिङ्गलाक्षाय नमः। ॐ उग्रनेत्राय नमः। ॐ क्रूरात्मने नमः। ॐ सुप्रसन्नाय नमः। ॐ घोराय नमः। ॐ भुजगेन्द्राय नमः। ॐ क्रूरलोचनाय नमः। ॐ छायासुताय नमः। ॐ नीलजीमूताय नमः। ॐ गदाधराय नमः। ॐ शिखिने नमः। ॐ चतुर्भुजाय नमः। ॐ तीक्ष्णदंष्ट्राय नमः। ॐ विकटाय नमः। ॐ खड्गधारिणे नमः। ॐ बीजरूपाय नमः। ॐ वरेण्याय नमः। ॐ शूलायुधाय नमः। ॐ महाबलाय नमः। ॐ पिङ्गलाय नमः। ॐ मेषवाहनाय नमः। ॐ घोररूपाय नमः। ॐ नीलवस्त्राय नमः। ॐ शूर्पाकाराय नमः। ॐ सुदीर्घाय नमः। ॐ अञ्जनाभाय नमः। ॐ कृष्णवस्त्राय नमः। ॐ धूम्रवर्णाय नमः। ॐ रौद्राय नमः। ॐ रक्तनेत्राय नमः। ॐ कपिलाक्षाय नमः। ॐ सूर्यशत्रवे नमः। ॐ तीक्ष्णदंष्ट्रिणे नमः। ॐ शिवप्रियाय नमः। ॐ महाकायाय नमः। ॐ भीषणाय नमः। ॐ महाभीमाय नमः। ॐ पूज्याय नमः। ॐ ग्रहाधिपाय नमः। ॐ कालार्पाय नमः। ॐ कालज्ञाय नमः। ॐ छायापुत्राय नमः। ॐ ग्रहाग्रण्याय नमः। ॐ क्रूरचेष्टाय नमः। ॐ सर्पराजाय नमः। ॐ भयङ्कर अनुग्रहाय नमः। ॐ सुस्थिराय नमः। ॐ महावीराय नमः। ॐ रक्तमाल्यधराय नमः। ॐ यमाग्रजाय नमः। ॐ तमोरूपाय नमः। ॐ महाशिरसे नमः। ॐ नीललोहिताय नमः। ॐ विरूपाक्षाय नमः। ॐ वैश्वानराय नमः। ॐ वरेण्याय नमः। ॐ अजिताय नमः। ॐ धूम्रलोचनाय नमः। ॐ असुरेन्द्राय नमः। ॐ गुह्याय नमः। ॐ छन्दोवाहनाय नमः। ॐ नीलपीताय नमः। ॐ वन्द्याय नमः। ॐ भानुशत्रवे नमः। ॐ सर्वपीडाहराय नमः। ॐ वरेण्याय नमः। ॐ क्रूरकर्मणे नमः। ॐ रौद्रनेत्राय नमः। ॐ वपुष्मते नमः। ॐ सिंहिकागर्भाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सुलोचनाय नमः। ॐ महाकालीप्रियाय नमः। ॐ ग्रहराजाय नमः। ॐ गुणात्मने नमः। ॐ केतुने नमः। ॐ कम्बलाय नमः। ॐ सर्ववन्द्याय नमः। ॐ स्वरभानवे नमः। ॐ गम्भीराय नमः। ॐ तुष्टाय नमः। ॐ पाशपाणये नमः। श्री शनि राहु केतु अष्टोत्तर शतनामावलिः। श्री शनि राहु केतु देवार्पणमस्तु।